श्रीगङ्गाकवचम् अधः विनियोगः। ॐ गङ्गायै नमः। गङ्गाकवचस्य विष्णुर्निशिविराट्छन्दः चतुर्दशपुरुष उद्धारण अर्धे पाठे विनियोगः। ॐ द्रव्यरूपा महाभागा स्नाने च तर्पणेऽपि च अभिषेके पूजने च पातु मां शुक्लरूपिणी। विष्णुपादप्रसूतासि वैष्णवी नामधारिणी। पाहि मां सर्वतो रक्षे गङ्गा त्रिपदगामिनी। मन्दाकिनी सदा पातु देहन्ते स्वर्गवल्लभा। अलकनन्दा च वामभागे पृथिव्यां यातु तिष्ठति। भोगवती च पाताले स्वर्गे मन्दाकिनी तदा। पञ्चाक्षरमिमं मन्त्रं यः पठेत् शृणुयादपि रोगी रोगात् प्रमुच्येत् बद्धो मुच्येत बन्धनात्। गुर्विणी जनयेत् पुत्रं वन्द्या पुत्रवती भवेत्। गङ्गा स्मरणमात्रेण निष्पापो जायते नरः। यः पठेत् गृहमध्ये तु गङ्गा स्नानफलं लभेत्। स्नानकाले पठेद्यस्तु शतकोटिफलं लभेत्। यः पठेत् प्रयतो भक्त्या मुक्तः कोटिकुलैः सह। इति श्री विष्णुयामले शिवपार्वतीसंवादे गङ्गाकवचं सम्पूर्णम्। श्रीगङ्गाकवचम् अधः विनियोगः। ॐ गङ्गायै नमः। गङ्गाकवचस्य विष्णुर्निशिविराट्छन्दः चतुर्दशपुरुष उद्धारण अर्धे पाठे विनियोगः। ॐ द्रव्यरूपा महाभागा स्नाने च तर्पणेऽपि च अभिषेके पूजने च पातु मां शुक्लरूपिणी। विष्णुपादप्रसूतासि वैष्णवी नामधारिणी। पाहि मां सर्वतो रक्षे गङ्गा त्रिपदगामिनी। मन्दाकिनी सदा पातु देहन्ते स्वर्गवल्लभा। अलकनन्दा च वामभागे पृथिव्यां यातु तिष्ठति। भोगवती च पाताले स्वर्गे मन्दाकिनी तदा। पञ्चाक्षरमिमं मन्त्रं यः पठेत् शृणुयादपि रोगी रोगात् प्रमुच्येत् बद्धो मुच्येत बन्धनात्। गुर्विणी जनयेत् पुत्रं वन्द्या पुत्रवती भवेत्। गङ्गा स्मरणमात्रेण निष्पापो जायते नरः। यः पठेत् गृहमध्ये तु गङ्गा स्नानफलं लभेत्। स्नानकाले पठेद्यस्तु शतकोटिफलं लभेत्। यः पठेत् प्रयतो भक्त्या मुक्तः कोटिकुलैः सह। इति श्री विष्णुयामले शिवपार्वतीसंवादे गङ्गाकवचं सम्पूर्णम्। श्रीगङ्गाकवचम् अधः विनियोगः। ॐ गङ्गायै नमः। गङ्गाकवचस्य विष्णुर्निशिविराट्छन्दः चतुर्दशपुरुष उद्धारण अर्धे पाठे विनियोगः। ॐ द्रव्यरूपा महाभागा स्नाने च तर्पणेऽपि च अभिषेके पूजने च पातु मां शुक्लरूपिणी। विष्णुपादप्रसूतासि वैष्णवी नामधारिणी। पाहि मां सर्वतो रक्षे गङ्गा त्रिपदगामिनी। मन्दाकिनी सदा पातु देहन्ते स्वर्गवल्लभा। अलकनन्दा च वामभागे पृथिव्यां यातु तिष्ठति। भोगवती च पाताले स्वर्गे मन्दाकिनी तदा। पञ्चाक्षरमिमं मन्त्रं
यः पठेत् शृणुयादपि। रोगी रोगात् प्रमुच्येत् बद्धो मुच्येत बन्धनात्। गुर्विनी जनयेत् पुत्रं वन्द्या पुत्रवती भवेत्। गङ्गास्मरणमात्रेण निष्पापो जायते नरः। यः पठेत् गृहमध्ये तु गङ्गास्नानफलं लभेत्। स्नानकाले पठेद्यस्तु शतकोटिफलं लभेत्। यः पठेत् प्रयतो भक्त्या मुक्तः कोटिकुलैः सह। इति श्रीविष्णुयामले शिवपार्वतीसंवादे गङ्गाकवचं सम्पूर्णम्।